मङ्गलं कौशलेन्द्राय महनीय गुणाब्धये चक्रवर्ती तनूजाय सार्वभौमाय मङ्गलम् वेदवेदान्तवेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलम् विश्वामित्रान्तरङ्गाय मिथिलानगरीपतेः भाग्यानां परिपाकाय भव्यरूपाय मङ्गलम् पितृभक्ताय सततं भ्रातृभिः सह सीतया नन्दिताखिललोकाय रामभद्राय मङ्गलम् त्यक्तसाकेतवासाय चित्रकूटविहारिणे सेव्याय सर्वयमिनां धीरोदयाय मङ्गलम् सौमित्रिणा च जानक्या चापबाणासिधारिणे संसेव्याय सदा भक्त्या स्वामिने मम मङ्गलम् दण्डकारण्यवासाय खरदूषणशत्रवे गृध्राजाय भक्ताय मुक्तिदायास्तु मङ्गलम् सादरं सबरीदत्तफलमूलाभिलाषिणे सौलभ्यपरिपूर्णाय शक्तोद्रिक्ताय मङ्गलम् हनुमत्समवेताय हरिसाभीष्टदायिने बालिप्रमथनायास्तु महाधीराय मङ्गलम् श्रीमते रघुवीराय सेतुलङ्घितवसिन्धवे जितराक्षसराजाय रणधीराय मङ्गलम् विभीषणकृते प्रीत्या लङ्काभीष्टप्रदायिने सर्वलोकशरण्याय श्रीराघवाय मङ्गलम् आसाद्य नगरीं दिव्यामभिषक्ताय सीतया राजाधिराजराजाय रामभद्राय मङ्गलम् ब्रह्मादिदेवसेव्याय ब्रह्मण्याय महात्मने जानकीप्राणनाथाय रघुनाथाय मङ्गलम् श्रीसौम्यजामातृमुने कृपयास्मानुपेयुषे महते मम नाथाय रघुनाथाय मङ्गलम् मङ्गलाशासनपरैर्मदाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम् रम्यजामातृमुनीनां मङ्गलाशासनं कृतं त्रैलोक्याधिपतिः श्रीमान् करोतु मङ्गलं सदा। ॐ